वर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैज्यं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्. उत्तमं, धन्यवादाः. We should do Sandhi Vibhajanam for this. There are so many words. कुत्र पश्यामः वा? पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्. एकं पदमेव अत्र समस्तपदम्. संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्. अत्रापि सर्वम् एकपदमेव. संस्कृतस्य सदा भक्तो अत्र भक्तः विसर्गसन्धिः उकारः गुणः. वन्दे संस्कृतमातरम्. संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन्. अत्र आत्मानमाहुतं केवलं मेलनं खलु. आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्. कुत्र कुत्र पदान्ते अनुस्वारः दृश्यते सर्वत्र अनुस्वारसन्धिः. अस्तु, अद्य सन्धिः अपि वयं कुर्मः. प्रथमं अन्वयं कृत्वा अनन्तरं सन्धिमपि कुर्मः. अस्तु, षष्ठः पाठः, प्रथमः श्लोकः. स घोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्. का करोति? पदच्छेदः करोमि वा? करोतु. सः घोषः धार्तराष्ट्राणां हृदयानि व्यदारयत्. तत्र वि उपसर्ग अदारयत्. नभः च पृथ्वीं च एव तुमुलः व्यनुनादयन्. वि उपसर्ग अनुनादयन् इति मन्ये. तर्हि सः घोष तत्र विसर्गसन्धि विसर्गस्य लोप. घोषो अत्रापि विसर्गसन्धि. धार्तराष्ट्राणां तत्र अनुस्वारसन्धि. एकनिमिषं. सः घोषः इति सम्यक् न दृश्यते खलु. सः घोषः तत्र विसर्गसन्धिः लोपः. विसर्गस्य लोपः खलु. तत् विशिष्टम् अस्ति खलु. सः अत्र आम् आम् विशेषनियमः तत्र. सः एषः. तस्मात् अनन्तरम् अकारं विना किमपि वर्णः अस्ति चेत् तदा लोपः भवति. अस्तु, अत्र विसर्गसन्धिः उकारः. उकारस्य गुणः अस्ति. गुणं भूत्वा ओकारः भवति. अत्र अनुस्वारसन्धि. अनुस्वारसन्धिः. हृदयानि व्यदारयत्. नभः च तत् विसर्गस्य सकारादेश अनन्तरं च्युत्वं भवति. अत्र नभः च नभश्च अनन्तरं नभश्च इति.
नभश्च उत्तमम् अनन्तरं पृथ्वीं तत्रापि किम् अनुस्वारसन्धि च एव तत्र च एव तत्र वृद्धि वृद्धिसन्धिः उत्तमम् तुमुलः अनन्तरं तत्रापि उकारस्य गुणः विसर्गस्य उत्तमम् अत्रापि सन्धिः भवति अस्तु अस्तु स्पष्टम् इदानीं पदस्य व्याकरणांशः प्रतिपदार्थः वदति वा भवति एव अहं न कृतवती सः तु तच् शब्दस्य प्रथमपुरुष एकवचनम् अतः असौ इति स्वीकर्तुं शक्नुमः सः इत्युक्ते असौ अधः शब्दस्य पुंलिङ्गे असौ असौ ओके अनन्तरं पुनः एकवारं वदतु तद् शब्द अत्र तद् इत्युक्ते दूरे अस्ति चेत् वयं तद् इति वदामः खलु समीपे अस्ति चेत् एतत् तादृशम् इदं शब्दः अपि अस्ति अधस् शब्दः इत्यपि अस्ति अस्माकं प्रवेश पुस्तके अस्ति अन्ते पश्यतु तत्र पुंलिङ्गः अधस् शब्दः असौ इति एकवचने भवति अमु इति किमपि भवति खलु द्विवचने असु अमु अमी इति भवति असु अमु अमी असौ क्षम्यताम् असौ अमु अमी एतत् रूपं मया पाठनं करणीयं स्त्रीलिङ्गे अपि असौ अमु अमूः इति भवति नपुंसकलिङ्गे अधः अमु अमूनि इति so but this one is tad only, right? Saha प्रतिपदार्थः वदति सः okay I was just saying why is it changing अर्थः न क्षम्यतां पर्यायशब्दः okay अस्तु अनन्तरं घोषः अकारान्तपुल्लिङ्गशब्दः प्रथमपुरुष एकवचनं घोष इत्युक्ते नादः प्रथमविभक्ति अहं प्रथमपुरुष ओके घोष इत्युक्ते नादः खलु घोष अथवा नाय्स् शब्दः आरवः इत्यपि वयं स्वीकर्तुं शक्नुमः शब्दः घोषः इत्युक्ते अकारान्तः पुंलिङ्गः प्रथमा विभक्तिः एकवचनम् अस्तु घोषः अनन्तरं धार्तराष्ट्राणां तत्रापि आकारान्तपुल्लिङ्ग षष्ठी बहुवचनं किन्तु धार्तराष्ट्राणां तस्य समस्तपदं कौरवाणाम् अर्थमेव खलु अतः कौरवाणां धार्तराष्ट्राणां कौरवाणाम् इति धृतराष्ट्रस्य पुत्राणां तदपि सम्यक् हृदयानि धार्तराष्ट्र हृदयानि किं वदामः हृदयमूल्ये खलु सर्वेषां हृदयानि व्याधारयत् किं व्याधारयत् हृदयानि मनांसि अत्र किम् मनांसि मनःशब्दः Oh, you are talking about okay. मनांसि अहं तत्र क्रियापदस्य अस्तु हृदयं मनांसि मनांसि सकारान्त नपुंसकलिङ्गम् वि आदरयत् किं तस्य पर्यायशब्दः व्यदारयत् is to कम्पनं
karoti kalu Ah, or अत्र like वि इति उपसर्गः धृ धातुः अस्तु dhru dhatu kintu it is निजन्तमस्ति the meaning is meaning to hurt that No, no. dhru dhatu trayam asti to scatter, to scatter, to shatter, tadrisham bhavati. So the sound is resounding, right? So it is scattering everywhere. right But here the scatter is for the heart. So hridayani vyadarayat. Kriya padam asti. Hridayani vyadarayat. yeah It is renting the hearts of the Kauravas. अस्तु व्यदारयत् इति अत्र लङ्लकारः लङ्लकारः वि अदारयत् व्यदारयत् इति भवति langlakara asti I was looking for paryaya shabda akampayat kampanam akampayat I don't know what would be Akhandayat, it's given it's given as akhandayat in the Gita Pravesha book. Akhandayat. Khandanam ityukte it cuts the thing, but Khandanam is to cut, right? Oh, you don't cut you. You will give vibrations or akampayat, you could say, right? I mean, Vyadarayat is cut or tear, right? Tearing. Akampayat is more appropriate. Akampayat. yeah, because it should vibrate. Trembling, You don't trembling cut the your heart. heart. The noise doesn't cut. The noise creates vibrations in your. Yes. यदि शब्दं करोति तत्र भित्त्या अस्माकं न भवति किम्? No, the noise can break also, right? If it is too loud, you can break. See, it was like it went as if it is tearing, it is piercing through, kind of a thing. That is the meaning I took it. It is was going into the hearts of the people. Okay. No, whatever it is, I that is the meaning I got from the book. Okay. न खण्ड इति धातुः भ्वादिगणे भवति तत्र to break, to fragment, to shatter अपि अस्ति. अस्ति. Okay. व्यदारयत् इत्युक्ते to shatter. Shatter. Okay. अखण्डयत् इति सम्यक् एव. Okay. अखण्डयत्. Okay. नभश्च नभः तत्र नभयुक्ते इत्युक्ते heaven स्वर्ग no आकाशः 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 नभः च नभस् इति I think that is sakaranta napunsakalinga or linga नपुंसकलिङ्ग पदमेव सम्यक् द्वितीय विभक्ति एकः आकाशम् इति पर्यायपदम् आकाशं पृथ्वीं पर्यायपदम् पृथ्वीं वसुधरा right वसुधा अपि पृथिवी एव वसुधा च एव कृपया वदतु पृथिवीम् इति पदस्य व्याकरण सारी ईकारान्त स्त्रीलिंग द्वितीय एकवचनं च अव्ययपदं वसुधां भूमिं वसुधां च अव्ययी पदम् एव अव्ययी तुमुल इत्युक्ते तुमुलः घोरः वरि अघोरः घोरः violent. घोरः अनन्तरं सन्नादः इत्यपि अहम् अत्र लिखितवती एकवारं पश्यामि घोरः अस्ति तदा अहं जानामि घोरः सन्नादः अपि अस्ति घोरः सन्नादः वि अनुनादयन्
अनुनादयन् व्यनुनादयन् क्षमामि आचार्य अहं न किमपि न कृतवती मम किमपि नास्ति। कार्यम् आगतम् व्यनुनादयन् इति अत्र शत्रु अस्तु what is the शत्रु someone प्रत्ययः called Yeah, that's what I was thinking. It should be a Takarantam. अनुनादयन् is शत्रु प्रत्यय शत्रु It is प्रत्ययः like patantau. पठन्तौ आमामां सत्यं तर्हि अतः विशेषणं स इत्यस्य विशेषणम् अनुनादयन् सः घोष इति भवति किम् आमाम् आं घोषस्य विशेषणं भवति तकारान्तः पुंलिङ्गः एकवचनं प्रथमविभक्तिः एकवचनं वचनं वि उपसर्ग अनुनादयन् क्षमामि याचे अद्य मम शिरः मन्दं न चिन्ता नास्ति भवती सम्यक् एव करोति my brain is not working प्रतिपदार्थः किं भवति व्यनुनादयन् इत्युक्ते इट् एकोस् इट् रीसौण्ड्स् इति अर्थः भवति प्रतिध्वनि प्रतिध्वनयन् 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 प्रतिशब्दयन् ओके ओके अस्तु ध्वनयति प्रतिध्वनयन् अत्र There is a word in Rudra. There is in Rudram. There is a word for echo. I don't remember what it is. प्रतिध्वनि इति मया सामान्यतया श्रुतं प्रतिध्वनि श्रुता श्रुता ध्वनिः खलु श्रुतः ध्वनि पुल्लिङ्गशब्दः किम् आं ध्वनिः श्रुतः ओके श्रुतः अस्तु अन्यत् अहं रुद्रं प्रायः तत्र अन्यत् अपि शब्दः भवेयुः Yeah, I don't know. That's what I will find out. Maybe Ramurthy Mahodaya will know. In Rudram, there is one word for echo. I know the mantram, but I don't know the. Next time when I hear, I will note it down and then I'll let you know. उत्तमम् अस्तु स्पष्टं वा एतावत् पर्यन्तं सः घोषः इत्युक्ते सौण्ड् शब्दः धातराष्ट्राणां कौरवाणां हृदयानि मनांसि व्यदारयत् अखण्डयत् अनन्तरं नभः च पृथिवीं च आकाशं च पृथिवीम् इत्युक्ते वसुधां च भूमिं च तत् नभः इत्यस्य अन्यत् अर्थम् अस्ति किम् Akasham. स्वर्गः some gum I will let you know नभः स्वर्गं समानवत् स्वर्गम् oh swargam no I had वदामि अस्तु चिन्ता नास्ति महोदय अग्रे गच्छतु अहम् आकाशमेव जानामि अस्तु अनन्तरं तुमुलः इत्युक्ते घोरः घोरः इति अर्थः टुमल्टुवस् इति अस्ति आङ्ग्लभाषायाम् अनन्तरं व्यनुनादयन् इत्युक्ते प्रतिध्वनयन् प्रतिशब्दयन् रिसौण्डिङ्ग् सौण्ड् इति अर्थः अस्तु इदानीं अस्तु वाक्यविश्लेषणं कृत्वा अन्वयरचनां कुर्मः खम् इति अहं स्मरामि खम अथवा खम् नभः वा ओ अस्तु न जानामि अस्तु इदानीम् अन्य कोऽपि करोति वा अहं वाक्यविश्लेषणम् अन्वयरचनां करोतु भगिनि क्रियापदं व्यदारयत् उत्तमं कः व्यदारयत् घोषः घोषः व्यदारयत् कः घोषः व्यदारयत् सः घोषः व्यदारयत् कीदृशः घोषः व्यदारयत् तुमुलः घोषः व्यदारयत् उत्तमं कानि व्यदारयत् हृदयानि व्यदारयत् केषां हृदयानि व्यदारयत् धार्तराष्ट्राणां
हृदयानि व्यधारयत्. उत्तमम्. किं कुर्वन् व्यधारयत् व्यनुनादयन् व्यधारयत्. उत्तमम्. Then किं व्यनुनादयन् नभः. पुनः कां व्यनुनादयन् पृथ्वीं च. पृथ्वीं च. अतः अत्र अन्वयः क्रियापदं व्यधारयत्. प्रथमायां घोषः सः तुमुलः व्यनुनादयन् इति प्रथमायां प्रथमान्ताः. अस्तु. अनन्तरं द्वितीयान्तः हृदयानि नभः पृथ्वीम् इति द्वितीयायां. षष्ठी धार्तराष्ट्राणाम्. अस्तु. अनन्तरम् अव्ययानि इति यदा वयं पश्यामः च एव अन्यत् किमपि अस्ति वा न च एव इति अव्ययानि अव्ययपदानि. अस्तु. इदानीं अन्वयरचनां प्रथमं क्रियापदं व्यधारयत्. प्रथमान्ताः के पदानि? प्रथमान्ताः के? सः घोषः तुमुलः व्यनुनादयन्. अतः प्रथमं व्यधारयत्. कः व्यधारयत्? सः घोषः व्यधारयत्. कीदृशः घोषः? तुमुलः घोषः. तुमुलः घोषः, that loud noise, that tumultuous sound. Vyadarayat. Okay, it rent something, it shattered something. Kani vyadarayat? Hridayani, it shattered the hearts. Kesham hridayani? Dharta Rashtranam, Kauravanam hridayani vyadarayat. It shattered the hearts of Dhritarashtra's sons. Kim kurvan vyadarayat? Vyanunadayan. That sound, what was that sound doing? It was resounding, echoing. Echoing where? Iti yada vayam pichamah. Kim Vyanunadayan? Nabaha Vyanunadayan. Punaha Kam Vyanunadayan. Prithvim Vyanunadayan. So it was resounding, that roar, that sound was resounding in both the sky and the earth, and the tumultuous sound rent the hearts of Dhritarashtra's sons. Iteva artha bhavati atra. Astu. So अन्वयः सः तुमुलः घोषः नभः पृथ्वीं च व्यनुनादयन् धार्तराष्ट्राणां हृदयानि व्यधारयत्. उत्तमम्. स्पष्टं? सः तुमुलः घोषः नभः पृथ्वीं च एव व्यनुनादयन् धार्तराष्ट्राणां हृदयानि व्यधारयत्. अस्तु. इदानीं तात्पर्यं वक्तुं शक्नोति वा महोदय? प्रयत्नं करोमि. करोतु. तत्र बहून् क्षम्यतां, भवन्तः जानन्ति खलु घोषः इत्युक्ते किम् इति? वाट् इस् द सौण्ड्? वयं पूर्वमेव दृष्टवन्तः. केवलं पाण्डवः माधवः इत्येव अत्र अस्ति, परन्तु तस्मात् परं केचन श्लोकाः सन्ति. तत्र सर्वे ये पाण्डवानां सेनायां सन्ति ते सर्वे शङ्खं वादितवन्तः. अस्तु. सः शब्दः एव अत्र. पाण्डव सैन्यानां सैन्यस्य वीराः शङ्खनादं अधम कृतवन्तः. शङ्खनादं कृतवन्तः. तद् शङ्खनादस्य घोष सः घोषः आकाशं भूमौ अपि भूमिं च प्रतिध्वनयन् कौरवाणां हृदयानि अखण्डयत्. उत्तमम्. हृदयानि अखण्डयत्.
Hrudayani or manamsi hrudayat. Hmm. We can use some of the words same, right? In the Tatparya. We need to change every word? Not necessarily, right? I wouldn't change for saha and all of that. Cha, eva. But Hrudayani is more meaningful for me than manamsi. Manamsi. Familiarity asti खलु भवत्याः हृदयानि इति पदं familiar अस्ति अतः परिचयम् अस्ति तस्य अतः एव मनांसि सम्यक् न भवति परन्तु मनांसि तत्र पर्यायपदमेव. No, but in Tatparyam, is it okay to use Hrudayani rather than manamsi? Because it's not wrong to use Hrudayani, but when we do Tatparyam, we are trying to explain what the shloka is about. So we try to use as much of paryaya padam as possible. Okay. अस्तु स्पष्टं वा कुत्रापि सन्देहः अस्ति वा नो चेत् अग्रे गच्छामः. अत्र श्लोकद्वयम् अस्ति. किमर्थम् अत्रैव समापयति सः. एतद् वाक्यमस्ति खलु प्रथमं त्रीणि वाक्यानि अत्र अस्ति खलु. वाक्यानि इति न वदामः. पादः वा त्रयः पादाः मिलित्वा एव भवति एकं वाक्यं भवति. अस्तु अतः एव किञ्चित् बृहत् इव दृश्यते परन्तु सरलः एव. अहम् एकवारं पठामि. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुर्द्यम्य पाण्डवः हृषीकेशं तदा वाक्यमिदामह महीपते सेनयोरुभयोर्मध्ये रथं स्थापय मे अच्युत इति. प्रथमम् एतत् वयं कुर्मः. अनन्तरम् अन्तिमवाक्यस्य अन्वयं कुर्मः. अस्तु. अहं प्रथमपङ्क्ति प्रयत्नं करोतु महोदय. करोमि. अत व्यवस्थितान् अत एकपदम् व्यवस्थितान् तदपि एकपदं दृष्ट्वा अत्र दृष्ट्वा त्वान्तपदम् सम्यक् अव्ययं धार्तराष्ट्रान् एकपदम् एव अस्ति. पूर्वे धार्तराष्ट्राणाम् इति आगच्छति पूर्वश्लोके. सो अत्र धार्तराष्ट्रान् सत्यं तत्र षष्ठी अत्र द्वितीया. कपिध्वजः तत्रापि एकपदम् एव तिष्ठति. प्रवृत्ते शस्त्रसम्पादे तदपि एकपदं तिष्ठति. अत्र धनुः अहं मन्ये अत्र रेपः प्रायः भवति. विसर्गात् परे विसर्गात् विसर्गस्य स्थाने रेपः तिष्ठति. उकार अपि उद्यम्य. उत्तमम्. उद्यम्य अत्र यप् उद्यम्य पाण्डवः पदविभागं प्रथमश्लोकं तत्र गच्छति. उत्तमं महोदय उत्तमम्. एतदपि करोतु कृपया. केवलम् एतत्. ऋषिकेशं तत्रापि एकपदम् अपि तिष्ठति. तदा वाक्यम् इदम् आह. उत्तमं. वाक्यम् आह. त्रीणि पदानि अत्र सन्ति. महीपते. उत्तमम्.
उत्तमं महीपते इति अत्र सम्बोधना सम्बोधना वाक्यम् इदम् आह आह इत्युक्ते उक्तवान् इति वाक्यम् इदम् आह उत्तमम् इदानीं सन्धिं करोतु भाषापाके एतस्मिन् आह इत्यस्य किञ्चित् पाठनमस्ति ओ एवं वा भाषापाक तत्र ब्रूते इत्यस्य आह इति आमाम्। आदेशः भवति प्रथमपुरुषे एकवचन इति पाठः अस्ति आमां सत्यं भगिनी प्रथमपङ्क्ते यत्किमपि सन्धिकार्यं न सन्ति इति अहं निर्णयामि प्रवृत्ते एकपदं सन्धिकार्यं नास्ति शस्त्र सम्पादे धनुः अत्र विसर्गं भवति रेपः भवति पदच्छेदं करोति चेत् तत्र धनुः उद्यम्य इति आगच्छति तत्र एव सन्धिकार्यं अस्ति पाण्डवः ऋषिकेशं सन्धिकार्यं नास्ति तदा अस्ति खलु सन्धिः कः अत्र अनुस्वारसन्धिः अस्ति अनुस्वारसन्धिः तदा वाक्यम् इदं तत्र गुणिताक्षरं गुणिताक्षरं वाक्यं तत्र सन्धिः नास्ति केवलं मेलनं नास्ति वाक्यम् इदम् आह तत्र स्वरसन्धि अस्ति कः सन्धिः आह इम् प्लस् आ मा इति न इदम् इति मकारः अस्ति मकारः आह अतः सन्धिः कः अत्र सन्धिः विद्यते कः सन्धिः इम् मकारः मा इति परिवर्तयति आमां क्षम्यतां मम दोषः अत्रापि सन्धिः नास्ति इदम् आह गुणिताक्षरं माः सत्यं महीपते उत्तमं महोदय अतः केवलम् अत्र सन्धिः अस्ति अस्तु अनन्तरं कुत्रापि अन्य अत्र अस्ति अस्तु तदा इति अत्र सन्धिः अस्ति अन्यत् किमपि नास्ति खलु एकवारं पश्यामि तदेव अन्तिमपङ्क्ते सेनयोः सम्यक् सेनयोः उभयः तत्र रेपः आगच्छति मध्ये उभयः मध्ये उभयः न महोदय उभयोः मध्ये सम्यक् उभयोः मध्ये रथं तत्र अनुस्वारसन्धि तिष्ठति उत्तमं स्थापय अव्ययं राइट that is अव्ययं नास्ति ल्यप् नास्ति स्थापय न स्थापय आज्ञा लोट् लकारः उत्तमं स्थापय इति स्थापय मे अच्युत तत्र पूर्वरूप सन्धि उत्तमम् अस्तु मे अच्युत सम्यक् उत्तमरीत्या कृतवान् भवान् विवरणं दातुं शक्नोति वा अथ इति पदस्य व्याकरणविवरणम् अथ मीन्स् नौ अथ
व्यवस्थितान् अथ व्यवस्थितान् दृष्ट्वा द्राद्राष्ट्रान् कपिध्वजः अथ इति अव्ययं खलु अव्ययम् अथ इति अव्ययम् अथ is more like an like we say atha dhyanam, that is now it is dhyanam we say, right? now after Now now iti vayam स्वीकर्तुं शक्नुमः अथ then vyavasthitan drishtva, vyavasthitan, that is seeing the state of things. व्यवस्थितान् इत्युक्ते अत्र ये ये सन्ति तां दृष्ट्वा व्यवस्थितान् पदस्य विवरणं व्यवस्थितः व्यवस्थितौ बहुवचनं आकारान्त पुल्लिंग पुल्लिंग द्वितीय विभक्ति बहुवचनम् उत्तमम् अकारान्तः पुंलिङ्गः द्वितीया विभक्तिः बहुवचनम् उत्तमं व्यवस्थितान् तत्रापि वि उपसर्ग अस्ति किं वियोग अवस्थितान् अस्ति अथवा व्यवस्थितान् अतः व्यवस्थितान् आम् दृष्ट्वा तत्र स्वान्तपदं दार्धराष्ट्रान् तत्र द्वितीया विभक्ति बहुवचनं पुल्लिङ्गशब्दम् एव द्राद्राष्ट्रान् अकारान्तः पुंलिङ्गः द्वितीया विभक्ति बहुवचनं व्यवस्थितान् इति पदस्य अर्थः कः महोदय भवान् उक्तवान् वा संस्कृते व्यवस्थितान् अहं चिन्तयामि तत्र तत्र युद्धभूमौ युद्धभूमे स्थिति सज्जाः सन्ति ते सर्वे तत्र सज्जाः सन्ति सज्जाः they are all ready waiting and they are all ready prepared इति वदामः खलु ओके अतः द्राद्राष्ट्रान् दार्तराष्ट्रान् कौरवान् कपिध्वजः ध्वजः अहं चिन्तयामि फ्लैग ध्वज मध्ये कपिः चिह्नम् अस्ति अहं चिन्तयामि आञ्जनेयः सत्यम् आञ्जनेयः तत्र भवति ध्वजः इति पदस्य पर्यायपदं ध्वजः पताकः इति स्वीकर्तुं शक्नुमः in dance there is a mudra pataka tripataka अहं न जानामि प्रवृत्ते प्रवृत्ते शस्त्रसम्पाते इति अत्र सतिसप्तमी अस्तु सतिसप्तमी कदा उपयोगं कुर्मः वयं यदा पिता आगच्छति तदा यदा जनकः आगच्छति तदा पुत्रः पठति इति एकं वाक्यं स्वीकुर्मः तत्र जनके आगच्छति सति पुत्रः पठति सप्तम्यां भवति सप्तम्याम् आम् सत्यं ज्ञापकक्रिया that is the so kriya more like shatru pratyaya two things are happening at the same time yes it is like one kriya is indicating another kriya two different things are happening at the same time but one is causing the other to happen okay so if this father comes, then next it's not causing it's basically indicating I shouldn't say causing one kriya indicates another kriya so when this is happening that is happening iti vadamah khalu so when the father isn't that the same thing shatru pratyaya two actions are happening at the same time is it shatru or shanach shatru will usually have one karta right one karta not necessary no shatru is always one karta one karta always one karta one karta one karta will have two kriya right yeah that's how shatru he is doing something and doing something else always one karta shatru is not two kartas patati
सः चिन्तयति पठति स चिन्तयन् पठति. No, सः गच्छन् बालकं दृश्यति. Yeah, but balakasya Gachantam, not Gachan Balakam. Gachantam Balakam. बालकं. The Gachantam is for the Balakam, not for the Saha. Saha Kevalam Pashyati Kevalam. Gachantam Balakam Pashyati, the going boy. He sees the going boy. Yeah. So going is the Shatra is for the Balakaha and not for the Saha. True, but the two actions are happening at the same time, right? No. The boy is going, he is seeing. Yes, No. Where are you applying the Shatra? You're only applying Shatra to one Karta, right? You're not applying Shatra to two Kartas. No. What I meant to say is two actions can be done by two different people. That's what. Yes, but that does not mean it But is doesn't Shatra. You can use Shatrapratyaya as a Visheshanam in these situations. But if you take it in Pratama, you'll only have one Karta doing both the actions, wherein you will have one or more actions, wherein you can have as many Shatra as possible. The Shatra is linked to only one Karta. Okay. But you can use a Shatra in other Vibhaktis, right? Can be used as a Visheshanam. That's what it is. Here in Sati Saptami, one action indicates another action. Okay. So here, what happens is Pravrite Shastra Sampate. Idanim Yuddhe Sarve Santi. Pravrite means beginning. So Shastra Sampate, when people started using their weapons, right? At that time, what happened? Pandavaha Dhanuhu Udyamya. Okay, he lifted his bow. Dhanuhu. Pandavaha Kim Kritavan? Pandavaha, he lifted his bow. Dhanuhu Udyamya. Kada? Pravrite Shastra Sampate. When people began to, in a war, what happens? They're about to discharge their weapons. Ayudam Kshipati. Hello. Tasmin Samaye Pandavaha Kim Kritavan Dhanuhu Udyamya. He lifted it. Dhanuhu Udyamya Tatra Dhanuhu Gandibam Utra Udyamya. Pandavaha. Chapam. Chapam. Pravrite ityukte kim bagini? Pravrite? Beginning. Okay. The war is just starting, you know. Kutra Pravrite iti asti khalu Pravrittaha. Atra Khita Pratyayaha. Pravrittaha Pratyayaha. Akarantaha Pumlingaha. Pullingaha Saptami Ekavachanam. Shastra Sampade Tatra api Shashti Saptami Ekavachanam Pullinga Padam Shastra Sampadaha. Uttamam. Anantaram Dhanuhu Ukaranta. Dhanus Shabdaha. Dhanush. Sakarantaha. Dhanush. Shakaranta. Dhanush. Chakshush and Dhanush. No. Sakarantaha. Sakarantaha Napumsakalingaha. Napumsaka. But Sakarantava. Sakarantaha Napumsakalingaha. Dhanus Shabdaha. Really? Napumsakalingaha. No, Dhanush, I thought it is Shakaranta Bagni. Chakshuhu Iva Bhasha Pravesha Pustakayam Asti. It's Chakshush. Dhanush is Shakaranta. Chakshuhu ityasya Rupani Bhavanti. So it's like Dhanusha is Shankarasha? No, Aushadasha. Pumlingaha. Aushada. No, Pumlingaha. Okay. Dhanuhu in the Gita Pravesha book. Napumsakalinga Shakaranta Napumsakalinga Dvitiya Vibhakti Ekavachanam. Dhanus ityeva asti atra. Dhanus. No. Shakaranta asti bhai. Vapuch, Dhanush, Chakshush, Shakaranta Napumsakalinga Shabdaha.
एकनिमिषम् पुल्लिङ्गः इति अस्ति सकारान्तः चापः प्राय तत्र लिङ्गद्वयं सम्भवति किल? न केवलं पुंलिङ्गः इत्येव अस्ति अत्र एकनिमिषं दृष्ट्वा वदामि सकारान्तः पुंलिङ्गः कुत्र अहं मन्ये धेनु समानवत् धनुः इति अहं न महोदय, No, धेनुः इति स्त्रीलिङ्ग स्त्रीलिङ्गं धेनुः स्त्रीलिङ्गं अस्तु इदानीं न जानामि अहं किञ्चित् अन्वेषणं कृत्वा वदामि ओके अस्तु उद्यम्य तत्र भगिनी धनुष बृहत् कुसुमाकरे दत्तमस्ति षकारान्त नपुंसकलिङ्ग ओ एवं वा धनुष धनुषि धनूंषि सकारान्त नपुंसकलिङ्ग धनुष अत्र अहं वाचस्पत्यां दृष्टवती अत्र बृहत् कुसुमाकरे तथैव दत्तम् अत्र Yeah, Dhanush, even in the RSS book, it is Dhanush only. Dhanush, Dhanuhu, Dhanushi, Dhanumshi. oh, it is like Madhu Sabdam. चक्षुः चक्षुषि चक्षुंषि अस्तु वयं शकारः एव स्वीकुर्मः परन्तु अत्र सकारः एव दत्तमस्ति कल्पद्रुमे सकारः इत्येव दत्तमस्ति आयुष् अपि आयुष् आयुः आयुष् वपुष् धनुष् दर्शयामि वा एकनिमिषं हविष् पश्यन्तु अत्र कल्पद्रुमः खलु कल्पद्रुमः अत्र धनुः इति पुंलिङ्गम् इति दत्तवन्तः अत्र पश्यन्तु सकारान्तः पुंलिङ्गः इति धनुः किन्तु प्राय तत् उणादि प्रत्ययः अस्ति अत्र पश्यन्तु चापः इति चापः एव पर्यायपदं चापः धनुः इति अत्रापि पश्यन्तु शब्दसागरे अपि धनुः अबो धनुस् न जानामि एकवारं दृष्ट्वा वदामि अस्तु let me see in Ashtadhyayi what they have given. अग्रे गच्छामि भगिनी तव अष्टाध्यायी पश्यतु तस्मात् पर अनन्तरम् अहं पङ्क्ति पूरयामि धनुष् शङ्कः तत्र अस्ति उद्यम्य अहं मन्ये ल्यबन्तपदं पाण्डवः पाण्डवः अकारान्त पुल्लिङ्ग पुल्लिङ्ग प्रथमा विभक्ति एकवचनम् उत्तमम् अनन्तरं जया भगिनी त्वं करोषि तत्रापि तदेव अस्ति अष्टाध्यायीमपि धनुष् षकारान्त सकारान्त नास्ति शकारान्त चिन्ता नास्ति जया महोदय भवती करोति वा so I'm doing this one, right? ऋषिकेशम् ऋषिकेशम् okay ऋषिकेशं ऋषिकेशं तदा वाक्यम् इदं केवलं पदस्य परिचयः एव व्याकरण अंशः ऋषिकेशम् इत्युक्ते अकारान्तः ऋषिकेशं is ऋषिकेशः अकारान्त पुल्लिङ्ग द्वितीय विभक्ति एकवचनं ऋषिकेशं तदा अव्ययं वाक्यं
वाक्यं वाक्यं अकारान्त नपुंसकलिङ्गशब्दम् आम् प्रथमा अकारान्तः विभक्ति एकवचनं किं किं भगिनि नपुंसकलिङ्ग प्रथमा विभक्ति एकवचनं प्रथमा वा द्वितीय प्रथमा कथम् अत्र कपिध्वजः पाण्डवः वाक्यम् इदम् आह वाक्यमिदम् उक्तवान् कः इदं उक्तवान् पाण्डवः उक्तवान् वाक्यं किम् उक्तवान् वाक्यम् उक्तवान् अतः अत्र विभक्ति का वाक्यम् उक्तवान् Oh, okay. Then it will be Dvitiya vibhakti उत्तमम् ekavachanam. द्वितीया Yeah. अनन्तरं Idam this अन्तः idam is forget the vibhakti. मकारान्तः वाक्यम् Okay. इति वाक्यम् इति अस्ति खलु तत् पदस्य विशेषणम् Same thing. समानं भवति मकारान्तः नपुंसकलिङ्गः द्वितीया विभक्तिः एकवचनम् आह महीपते आह इति भ्रूधातुः आह इत्युक्ते अहं क्रियापदं भ्रूधातुः भूधातु ओके भूधातु लट्लकारः महीपते इस् प्रथमपुरुषः संबोधन विभक्ति महीपतिः सेनाकारान्तः महीपति राइट एकनिमिषं महोदय आह इति भ्रूधातुः लट्लकारः प्रथमपुरुषः एकवचनम् आह ब्रवीति इति वदामः खलु तदेव आह अनन्तरं महीपतिः इकारान्तः You said bruh, is it bru dhatu? ब्रू धातुः Oh, okay. This is new. Okay. महीपते संबोधन प्रथमा विभक्ति उत्तमम् इकारान्तः पुंलिङ्गः इकारान्तः पुल्लिङ्गशब्दः संबोधन प्रथमा विभक्ति सेनयोरुभयोर्मध्ये सेनयोः is it will be द्विवचनं उभयोः सेनयोः इति पदस्य कः विवरणं ददातु कृपया सेनः आकारान्तः पुल्लिङ्गशब्दः न आकारान्तः स्त्रीलिङ्गः सेन आकारान्तः स्त्रीलिङ्गः आकारान्तः स्त्रीलिङ्ग विभक्ति सेनयोः मध्ये इति स्वीकरोतु सेनयोः मध्ये इत्युक्ते विभक्तिः it will be panchami it will be न it will be सेनयोः मध्ये middle of the army अतः षष्टि it will be सप्तमी षष्टि बहुवचनम् आम् पञ्चमी बहुवचनम् इत्युक्ते सेनाभ्याम् इति भवति खलु सेनयोः मध्ये मिडल ऑफ द आर्मी अतः षष्टि विभक्तिः द्विवचनं षष्टि द्विवचनं सेनयोः अनन्तरम् उभयोः इति पदस्य विशेषणं भवति समानं भवति तत्रापि सेनयोः उभयोः समानं मध्ये is in the middle should be saptami right saptami madhya उत्तमम् अकारान्तः is it like madhya अकारान्त पुल्लिङ्ग शब्दः सप्तमी विभक्ति नपुंसकलिङ्गः is it madhyam or मध्यं मध्ये see madhyam right madhyam we default to napumsakalingam okay so napumsakalingam saptami napumsakalinga shabdam
सप्तमी विभक्ति एकवचनम्। एकवचनम् उत्तमम्। अनन्तरं रथं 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 is so that रथः अकारान्त पुल्लिङ्ग शब्दः द्वितीय विभक्ति एकवचनम् उत्तमम्। स्थापय स्थापय is don't remember what स्थापय is it like a लोट् लकार स्थापय आमाम् उत्तमं लोट् लकारः स्था धातुः लोट् लकारः स्थापय is like लोट् लकार मध्यमपुरुषः मध्यमपुरुष एकवचनम् अस्तु त्वं स्थापय एकवचनं मे then मे अच्युत my lord स्थापय रथं मे स्थापय मे अच्युत मे मे is like a षष्ठी my मम मे मम मे my lord अस्मद् शब्दः mama दकारान्तः and me yeah mama me स्त्रीलिङ्गकः my lord my अच्युत mama me my lord नास्ति तत्र अस्मत् मे शब्दः रथं षष्ठी मम रथं स्थापय इति मे रथम् इति भवति अस्तु अच्युत हे अच्युत मम रथं मम रथं सेनयोः उभयोः मध्ये स्थापय इति वदति मध्ये अर्जुनः वदति my रथं अतः मे इति पदस्य विवरणं किं दकारान्तः स्त्रीलिङ्गकः अस्मद् शब्दः सर्वनाम अस्तु षष्ठी विभक्तिः एकवचनम् अच्युत अत्र अकारान्तः पुल्लिङ्गः एकवचनं सम्बोधन प्रथमा विभक्तिः एकवचनम् अस्तु अत्र उभयोः इति अस्ति खलु सम्बोधन प्रथमा अत्र विभक्ति सेना इति स्त्रीलिङ्गे अस्ति अतः उभयोः अपि उभा शब्दः स्त्रीलिङ्गे अत्रापि सर्वनामः एव सर्वनामपदम् उभा इति स्त्रीलिङ्गे षष्ठी एकवचनम् आकारान्तः स्त्रीलिङ्गः षष्ठी विभक्तिः द्विवचनम् अस्तु अनन्तरम् अत्र उद्यम्य इति दृष्टवन्तः अत्र उत् इति उपसर्गः उत् इति उपसर्गः हम् इति धातुः सत्यं वा एकवारं पश्यामि ओके हम् इति धातुः उद्यम्य इति आगच्छति एकनिमिषं दृष्ट्वा वदामि सेनयोरुभयोर्मध्ये रथं स्थापय where are you telling hum dhatu उद्यम्य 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 third that second line okay Rishikesha second line भगिनी oh second line धनुरुद्यम्य okay उत् हम् इति धातुः lifting it up right lifting it up उत् हम् धातुः उद्यम्य इति भवति अस्तु ओ हम्य अस्ति हम्मति हम्मतः हम्मन्ति is it getting ready like like sajjita sajjikritva something like that or lifting up lifting or picking up lifting up lifting okay. ut means always up ut lifting becomes udgachati like that atra ut plus hamya or hamya hum dhatuh lyap that's lyap suffix hello pratyayah lyap yeah udyamya iti bhavati hum dhatuh अस्तु एतावत् पर्यन्तं स्पष्टं वा इदानीम् अहं वाक्यविश्लेषणं करोमि अनन्तरम् अन्य कोऽपि अन्वयरचनां करोतु अथ अव्ययम् अत्र क्रियापदम् इति पश्यामः चेत् आह इति क्रियापदं स्थापय इत्यपि क्रियापदम् इदानीम् अहं स्थापय त्यजामि एतद् वाक्यं त्यजामि एतस्य वाक्यविश्लेषणं करोमि आह इति कपिध्वजः पाण्डवः इति प्रथमान्ताः अस्तु अनन्तरं धार्तराष्ट्रान् व्यवस्थितान् धनुः हृषिकेशं वाक्यम् इदं सर्वं द्वितीयान्ताः
अस्तु कथं वयं जानीमः आह इति अस्ति पाण्डवः आह पाण्डवः इदं वाक्यम् आह अत्र इदं वाक्यम् इति द्वितीया अस्तु तदनन्तरं कम् आह अत्र आह इति पदम् इति क्रियापदं द्विकर्मकः वयं यदा पृच्छामः वदामः द्विकर्मकः भवति खलु अतः एकं कर्मपदं वाक्यम् आह अपरं कर्मपदं ऋषिकेशम् इति भवति अस्तु ऋषिकेशं वाक्यम् आह इति आगच्छति अनन्तरं दृष्ट्वा इति त्वान्तमस्ति तस्मात् पूर्वं ये पदा ये कर्मपदानि के इति पश्यामः चेत् व्यवस्थितान् धातुराष्ट्रान् अतः तदपि द्वितीयायां भवति अनन्तरम् उद्यम्य इति अस्ति ल्यप् ल्यप् इति ल्यप् अत्रापि कर्मपदं धनुः इत्येव भवति अतः एतदपि द्वितीयायामेव भवति अस्तु see when you have ल्यप् when you have twantam when you have shatrantam shanajantam the words the karmas that are associated with these words will always be in dvitiya okay so whenever you see drishtva whenever you see udyamya whenever you see any shatru form right quickly check what word is associated with it will be in dvitiya okay aham even with tumun also aham pathami aham ichhami aham pathitum ichhami aham किं पठितुम् इच्छामि पुस्तकं पठितुम् इच्छामि तत्र पुस्तकं द्वितीया सः आगतवान् सः दृष्ट्वा आगतवान् सः बालकं दृष्ट्वा आगतवान् तत्र दृष्ट्वा इति अस्ति तथापि द्वितीया एव तादृशं भवति अस्तु इदानीं कोऽपि अन्वयरचनां करोति वा का करोति अहं करोमि करोतु महोदय एकनिमिषं क्षम्यताम् अहं द्वितीयान्तम् उक्तवती खलु अनन्तरम् उद्यम्य दृष्ट्वा इति उत्तम्य दृष्ट्वा अत एतत् सर्वम् अव्ययानि अनन्तरं प्रवृत्ते शस्त्रसम्पाते सप्तमी अस्तु आम् महीपते सम्बोधना संबोधन प्रथमा तदापि इदानीं भवती करोतु कृपया so taking the first three sentence sambodhana mahipate he mahipate he mahipate would be the first then kriya padam is you said ha aha uttamam kaha aha pandavah aha then कीदृशः पाण्डवः is kapidvajah pandavah right now we have kapidvajah pandavah aha so we have idanim kartrupadam asti anantaram kriyapadam asti karmapadam avashyakam kapidvajah pandavah kim aha kim then vakyam idam aha idam vakyam aha उत्तमम् इदं वाक्यम् आह परन्तु आह इति पदं द्विकर्मकः एकं कर्मपदं समाप्तम् अपरं कर्मपदं ऋषिकेशम् आह अतः प्रश्नः कथं भवति पुनः not पुनः पुनः कम् आह पाण्डवः कपिध्वजः पाण्डवः कम् आह ऋषिकेशम् आह उत्तमम् So it's a full sentence so far now. Kapidvajah Pandavah Rishikesham idam vakyam aha. Uttamam. Idanim atra twantamapि अस्ति ल्यबन्तमपि अस्ति किं कृत्वा आह दृष्ट्वा आह किं दृष्ट्वा कान् दृष्ट्वा आह व्यवस्थितान् और राष्ट्रान् धातराष्ट्रान् दृष्ट्वा आह having seen the धातराष्ट्रान् he said okay and कीदृशान् धातराष्ट्रान् व्यवस्थितान् धातराष्ट्रान् दृष्ट्वा आह उत्तमम् then
This one, this pravrutte shastra sampate shashti vibhakti. kada Saptami इत्यपि वयं vibhakti. वक्तुं शक्नुमः kada दृष्ट्वा अथ Atha. अनन्तरं Then again one more is there. Drishta किं punaha kema kim krutva aha danur danuhu किं कृत्वा उद्यम्य udyamya then किं कृत्वा उद्यम्य अनन्तरं kim, because this is napumsakalinga. अस्तु न जानीमः खलु तत्र किञ्चित् भ्रमः अस्ति इदानीं नपुंसकलिङ्गमेव स्वीकुर्मः किं किं danuhu udyamya. So far it is atah vyavasthitan dartarashtran drishtva danuhu udyamya kapidvajah pandavah ऋषिकेशम idam vakyam aha. उत्तमम् अस्तु So far then next kada we said we could have added atha also at the beginning. अथ तदा अपि अस्ति अत्र अथ तदा इत्यपि वयं वक्तुं शक्नुमः इदानीं शस्त्रसम्पाते इति सति सप्तमी अत्र कदा हाह when did he say यदा तदा एव खलु सति सप्तमी यदा तदा अतः तत्र प्रश्नः कदा इति भवति कदा आह इत्युक्ते प्रवृत्ते at the beginning of प्रवृत्ते at the beginning कस्मिन् प्रवृत्ते beginning of what शस्त्र सम्पाते beginning of the what do you say the releasing of the weapons iti vaktum shaknumaha. Okay, so it is like he saw them about to discharge their weapons. At that time he too took his bow. At the time of discharging of the weapons, at the time of discharging of the weapons, having seen the gathered Kurus who were ready to fight, okay, the gathered Kurus, the monkey bannered Pandavaha lifted his bow and said these words to Hrishikeshaha. Okay, first yeah, so full sentences. He mahipate atha atha shastra sampate pravrutte vyavasthitan dartarashtran drishtva danuhu udyamya kapidvajah pandavah ऋषिकेशम idam vakyam aha. Tada I forgot that tada. Tada aha. Astu? Tada aha. Spashtam va? Etavat paryantam spashtam va? Astu saralameva. Kutrapi samshayah asti chet kripaya pritchantu. संशयः नास्ति चेत् अग्रे गच्छामः. एतत् वाक्यमपि अस्ति. सेनयोः उभयोः मध्ये रथं स्थापय मे अच्युत इति अस्ति. अत्र मे इत्युक्ते मम रथम्. अत्र पुनः क्रियापदं का करोति, का नो चेत् कः करोति. सरलमेव एकं करोति. अहं करोमि. करोतु महोदय. स्थापय प्रथमं हे अच्युत इति वयं संबोधना हे अच्युत. किं स्थापय रथं किं स्थापय कं स्थापय रथं स्थापय. अत्र वयं कः स्थापय इत्यपि प्रष्टुं शक्नुमः. कः स्थापय त्वम् इति अध्याहर्तव्यम्. It's not there. Tvam is not there. So we are going to include it. So we can say kaha sthapaya tvam. Tvam sthapaya. Sthapaya. Tvam kam sthapaya. Ratham sthapaya. Ratham sthapaya. Kasmin sthapaya.
रथम् इत्युक्ते अत्र एतदपि अस्ति कस्य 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 रथं मम मम or मे रथं मे रथं स्थापय उत्तमम् कस्मिन् रथं स्थापय सेनयोः सेनयोः मध्ये स्थापय say like kutra कुत्रापि सम्यक् एव कुत्र स्थापय मध्ये स्थापय कुत्र स्थापय मध्ये स्थापय ओके मध्ये स्थापय अनन्तरम् इदानीं पुनः नो नो पुनः नास्ति अत्र एतदेव सप्तमी एतद्वयमपि षष्ठी खलु षष्ठी सेनयोः कस्य कयोः मध्ये रथं स्थापय सेनयोः मध्ये रथं स्थापय पुनः कयोः स्थापयः सेनयोः उभयोः मध्ये कीदृश्योः सेनयोः मध्ये उभयोः सेनयोः मध्ये what kind of two armies on both sides okay both armies okay कीदृशयोः मध्ये रथं स्थापय सेनयोः उभयोः मध्ये रथं स्थापय उत्तमम् अत्र उभयोः इति स्त्रीलिङ्गे अस्ति अतः कीदृश्योः कीदृशी इति शब्दः अतः कीदृश्योः सेनयोः उभयोः सेनयोः उत्तमं महोदय उत्तमः प्रयत्नः सेनयोः अपि षष्ठी स्त्रीलिङ्गम् आमां सत्यं द्विवचनं षष्ठी द्विवचनं सम्यक् आकारान्तः स्त्रीलिङ्गः षष्ठी द्विवचनं so this we can also ask like this also right kutra madhye kutra sthapaya madhye sthapaya kayoho madhye sthapaya ubayoho madhye sthapaya punah kayoho ubayo not punah kayoho ubayoho madhye sthapaya senayoho ubayoho मध्ये अपि सम्यक् एव चिन्ता नास्ति तदपि कर्तुं शक्नुमः अस्तु अतः हे अच्युत स्थापय कं स्थापय रथं स्थापय कस्य रथं मे रथं कुत्र स्थापय मध्ये स्थापय कयोः मध्ये सेनयोः मध्ये कीदृश्योः सेनयोः उभयोः सेनयोः अतः उभयोः सेनयोः हे अच्युत उभयोः सेनयोः मध्ये मे रथं स्थापय इति भवति अस्तु स्पष्टं वा स्पष्टं परन्तु बृहत् अस्ति आम् आम् प्रथमवारं खलु यदा भवान् द्वितीयवारं तृतीयवारं करोति चेत् सरलं भवति तात्पर्यं प्रमिला महोदय भवती प्रयत्नं करोति वा तात्पर्यं अन्य कोऽपि करोतु महोदय अहं चिन्ता नास्ति प्रयत्नं करोतु अहं साहाय्यं करिष्यामि भवती करोतु हे राजन् हे महीपते हे राजन् ओ करेक्ट हे राजन् किं उक्तवान् उक्तवान् अर्जुन खलु अर्जुनः अर्जुन किं कं कृष्णम् उद्दृश्य उक्तवान् अतः तदा तत्र तस्मिन् स्थाने समये तदा खलु समयः ओके तस्मिन् समये किं कपिध्वजः व्यवस्थितान् ओ कपिध्वजः पाठः उक्तवान् खलु आमाम् तर्हि किं वदामः कपिध्वजः
पातकः खलु ध्वजः इत्युक्ते पातकः। वानरपातकः हनुमान् गृहीत किन्तु तत्र वानरपातक तस्य रथस्य उपरि अस्ति खलु न तु सः कथं तत् विशेषणं भवति पाण्डवस्य रथस्य monkey उपरि bannered Arjuna. The monkey bannered Arjuna. Oh, the monkey bannered Arjuna. Arjuna. Kapidwajaha, monkey bannered. Okay, okay. It is a symbol, like erection. Hand symbol. True. Even I was thinking, why Arjuna and Kapidwajaha? Okay. Okay. Krishnam Uktavan Vyavasthitan. Tatra sthitan Dhratarapaham Kim Kauravanam Kauravan sthitan Kauravan Drishtva Pravrutesh Shastra Sampatte. During the Yuddha, right? Shastrasya prayogam kurvanti khalo tasmin samaye. Shastrasya Arabhamana. Can I say Arabhamana Shastra Kim Vadava? Prayuktam can we use? Arambha samaye. Can we say Prayuktam? Prayuktam samaye? It's the beginning of the thing. It's not he used in the being used. Arambha samaye. Okay, Arambha samaye. Kim Arambha samaye? Shastram Arambha samaye. Shastra prayogasya arambha samaye. Danu. Damya. Chapaha unniya. Udyamya lifting up unniya. Chapaha unniya. Chapam unniya. Kshamyatam. Chapam unniya. Okay, Danu unniya. Okay, Chapaha. Okay, Chapa unniya. Chapam unniya. Unniya. Vakyam. Atva Vachanam. Vachanam. Etat karuna. Vachanam is. Etat Vachanam. Uktavan. Uktavan va aha kalu latlakarah kalu. Latlakara. Vadati. Uktavan iti uktavati. Kshamyatam. Vadati. Latlakara eko. Okay. Vadati. Mama kim mama syandanam Achyuta mama syandanam Dvayoho seneho madhya Stapaya kim Stapaya atva Naya atva no. Naya is to take. Stapaya to Tishta iti asti. Tishta. Niveshaya iti api asti bhagini. Niveshaya iti api asti. Niveshaya. Niveshaya. So why all of a sudden it became Latlakara here? That's what I'm wondering because everywhere Uvacha, all these past tense, suddenly there is a past and that too Litlakara is used in this sense, but aha is like rooting. Is it? I know. I thought he said thus, and then we do in quotes, right? Okay. Maybe. Okay. What happens is in this right now, Sanjaya is telling Dhritarashtra all of this. He's commentating. Yeah, okay. So he's addressing Dhritarashtra over here. Sanjaya is addressing Dhritarashtra and saying, "Hey Mahipate, O king, this Kapidwajaha Pandavaha Vyavasitan Dhatarashram Drishtva Pravrite Shastra Sampate Danuhu Udyamya Rishikesham Idam Vakyam Aha Iti Sanjayaha Dhritarashram Vadati." So here I think Sanjaya Uvacha, all of this. And then here Arjuna Uvacha, and this part will be there. Yeah. No, because I'm unprepared and I have now missed the last class also, so I don't even know the flow of the things. I thought like Pandava, I was under the impression that he is saying this aha when I did that thing.
Aha is the. I did not link it to Sanjaya. I linked it to. No. Oh, This then aha is Pandavaha, Kapidvajaha, Pandavaha eva aha. Okay. okay. This thing is all, this entire thing is told by this Mahipate iti asti khalu. So here, Sanjaya is addressing Dhritarashtra. Astu, Sanjaya Dhritarashtram uddishya vadati Mahipate. And then Arjuna etatra. Okay. Arjuna. Okay. Arjuna is saying this. Avagatam. Iti vadati. Amam. Okay. So let's say Saraswati Mahodaya said thus. Iti. And then whatever you said, if I write it down in quotes, it will be in present tense, right? Okay. That's how I have understood it. That's how I have understood it. Okay. So he is narrating what is happening Yeah. to Dhritarashtra. Current. Mm. Right. Oh, what did you say that for Stapaya? What was the thing? Kriya Padam you said? Tishta. And then in the document there's also Aniveshava. Kim asti atra? Niveshaya. Kshamita. Niveshaya. Oh. Niveshaya. Niveshayati. Ityukte kim pashyamah cheyत्. Ni upasarga asti खलु तत्र अथवा निवेशये इत्येव धातुः अस्ति. Oh, vish dhatu. Is that Nivasati? Is it like that? Remember Oh. Oh, vas dhatu then. Is it vas? No, vas dhatu. Yeah, is it Nivasati? Nivasati is vas only, right? Niveshayati, Nivasati, like that. Vish dhatu. Which one are you? Sorry, I missed it. Ni upasargaha vish dhatu. Niveshaya. Paryaya padam bhagini. For what? Napaya iti padasya paryaya padam niveshaya. Ni upasargaha vish dhatu. Ekanamsam. Place. Wish is to enter, right? Praveshati. Tadrasham tatra nivashayati va. Prevent to spread. Yeah, I thought like it was Nivasati, Nivasati or something like that. वास करना एव भवती जया महोदय उत्तमरीत्या उक्तवती निवसति निवेशति समानमेव वास करना इति अस्ति अहं शेयर करोमि एकनिमिषं लेट् मी शेयर माय स्क्रीन विथ यू दृश्यते वा अत्र आमां कर्तरि मध्ये विशति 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 इत्युक्ते किं to enter iti asti atra parantu yada vayam to enter it is not to stay na pravishati iti asti khalu parantu yada vayam upasargam yojayamah tada arthasya artham bhinnam bhavati bhinnam bhavati amam atra pashyatu ni vishiti asti khalu nivesh karana vas karana nivesh karana vas nivesh okay nivesh is to enter you are saying. Yeah, Vishati and everything is enter, but how is that Stapaya is enter? It is not enter, Bhagini. The Moola Dhatu's meaning is enter. But when you add an Upasarga to it, the meaning will change. So here it is to stay there. Stapaya, put it over there, stay there. Don't we say Adi Tishtati? Like that, Nivasati. What Jaya Mahodaya said, right? The same meaning only over here. Here it is Niveshati. Okay, Niveshayati. So you stop my Nijanta Rupam. You stop my chariot there. So you place it there. Okay. Nivesh state. Okay. Always remember, whenever we add Upasarga, the meaning, it will either enhance the meaning or it will completely change the meaning of the word. Yeah, it will completely be opposite or something else. Yeah, it can also be opposite. Yes. And also it can become sakarmak or akarmak, right? It can become sakarmak and akarmak, yes. And also it can be atmanepadi and parasmepadi. Parasmai. Yes.
that A upasarga and B upasarga, I always get confused. Sometimes it becomes opposite. Sometimes it becomes enhancement. Like Yes. Jaya, Vijaya. It's enhancing, right? Victory. It changes, It is- Bhagini. That is true. That's true. There is, I don't know the logic behind it though. Right now we learn it as is. Maybe when we do the advanced Vyakarna, we might know why it is changing this way and that. Yeah. Swayameva Saraswati Bhagini Stotram Likitam Chet Atava whatever you intend, you can convey in your sloka and then explain it. The Tatparya. Yeah. Because people who are writing slokas, Joke of the day. they are writing slokas according to the imagination they have. See, only Saraswati Devi will be able to hear, nobody else. No, Bhagini. If I write slokas. Do you all want to do the sandhi, just a few sandhis, or shall we stop the class here? Atraiva sagayamaha va, no chet kinchit sandhim kartum ichunti va. Aham Shantah asti va. Stagayame kinchit Karyam asti karyam. va. Yeah, it's Chinta already nasti. 10:30. Yeah. Tomorrow is working day. Atraiva sagayamaha va. Shanti Yeah, mantreण ma'am. समापयामः. अस्तु, चिन्ता नास्ति. अहं गृहकार्यरूपेण ददामि वा तत् Sandhi karyam ha. सन्धिकार्यं कुर्वन्ति वा? आमां ददातु अहं क्लास् आमां नोट्स् मध्ये स्थापयामि. आमां गृहकार्यम् इति न क्लास् नोट्स् मध्ये स्थापयामि. कुर्वन्तु. आमां अस्तु. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांतिः. हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. धन्यवादः. पुनर्मिलामः. No need to submit the homework. You No. said?